श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 80तमः सर्गः। मकराक्षं हतं श्रुत्वा रावणः समितिञ्जयः क्रोधेन महताविष्टः दन्तान् कटकटापयन्। कुपितश्च तदा तत्र किं कार्यमिति चिन्तयन् आदिदेशाथ संक्रुद्धः रणायेन्द्रजितं सुतम्। जहि वीर महावीर्यौ भ्रातरौ रामलक्ष्मणौ अदृश्यो दृश्यमानो वा सर्वथा त्वं बलाधिकः। त्वं अप्रतिमकर्माणम् इन्द्रं जयसि संयुगे किं पुनर्मानुषौ दृष्ट्वा न वधिष्यसि संयुगे। तथोक्तो राक्षसेन्द्रेण प्रतिगृह्य पितुर्वचः यज्ञभूमौ स विधिवत् पावकं जुहवेन्द्रजित्। जुहवतश्चापि तत्राग्निं रक्तोष्णीषधराः स्त्रियः आजग्मुः तत्र सम्भ्रान्ताः राक्षस्यो यत्र रावणिः। शस्त्राणि शरपत्राणि समिधोऽथ विभीतकाः लोहितानि च वासांसि श्रुवं कार्ष्णायसं तथा। सर्वतोऽग्निं समास्तीर्य शरपत्रैः सतोमरैः छागस्य कृष्णवर्णस्य गलं जग्राह जीवतः। सकृदेव समिद्धस्य विधूमस्य महार्चिषः बभूवुस्तानि लिङ्गानि विजयं दर्शयन्ति च। प्रदक्षिणावर्तशिखः तप्तहाटकसन्निभः हविस्तत्प्रतिजग्राह पावकः स्वयमुत्थितः। हुत्वाग्निं तर्पयित्वा च देवदानवराक्षसान् आरुरोह रथश्रेष्ठम् अन्तर्धानगतं शुभम्। सवाजिभिश्चतुर्भिश्च बाणैश्च निशितैर्युतः आरोपितमहाचापः शुशुभे स्यन्दनोत्तमः। जाज्वल्यमानो वपुषा तपनीयपरिच्छदः मृगैश्चन्द्रार्धचन्द्रैश्च सरथः समलङ्कृतः। जाम्बूनदमहाकम्बुः दीप्तपावकसन्निभः बभूवेन्द्रजितः केतुः वैडूर्यसमलङ्कृतः। तेन चादित्यकल्पेन ब्रह्मास्त्रेण च पालितः स बभूव दुराधर्षः रावणिः सुमहाबलः। सोऽभिनिर्याय नगरात् इन्द्रजित् समितिञ्जयः हुताग्निं राक्षसैर्मन्त्रैः अन्तर्धानगतोऽब्रवीत्। अद्य हत्वा रणे यौतौ मिथ्या प्रव्राजितौ वने जयं पित्रे प्रदास्यामि रावणाय रणार्जितम्। अद्य निर्वानराम् उर्वीं हत्वा रामं सलक्ष्मणं करिष्ये परमप्रीतिं
इत्युक्त्वान्तरधीयत आपपाताथ संक्रुद्धः दशग्रीवेण चोदितः तीक्ष्णकार्मुकनाराचैः तीक्ष्णस्त्विन्द्ररिपूरणे स ददर्श महावीर्यौ नागौ त्रिशिरसाविव सृजन्ता विषुजालानि वीरौ वानरमध्यगौ इमौ ताविति सञ्चिन्त्य सज्जं कृत्वा च कार्मुकं सन्ततानेषु धाराभिः पर्जन्य इव वृष्टिमान् स तु वैहायसं प्राप्य सरथो रामलक्ष्मणौ आचक्षुर्विषये तिष्ठन् विव्याध निशितैः शरैः तौ तस्य शरवेगेन परीतौ रामलक्ष्मणौ धनुषी सशरे कृत्वा दिव्यमस्त्रं प्रचक्रतुः प्रच्छादयन्तौ गगनं शरजालैर्महाबलौ तमस्त्रैः सूर्यसङ्काशैः नैव पस्पृशतुः शरैः स हि धूमान्धकारञ्च चक्रे प्रच्छादयन्नभः दिशश्चान्तर्दधे श्रीमान् नीहारतमसावृताः नैव ज्यातलनिर्घोषः न च नेमिखुरस्वनः शुश्रुवे चरतस्तस्य न च रूपं प्रकाशते घनान्धकारे तिमिरे शरवर्षमिवाद्भुतं सववर्ष महाबाहुः नाराच शरवृष्टिभिः स रामं सूर्यसङ्काशैः शरैर्दत्तवरो भृशं विव्याध समरे क्रुद्धः सर्वगात्रेषु रावणिः तौ हन्यमानौ नाराचैः धाराभिरिव पर्वतौ हेमपुङ्खान् नरव्याघ्रौ तिग्मान् मुमुचतुः शरान् अन्तरिक्षे समासाद्य रावणिं कङ्कपत्रिणः निकृत्य पतगा भूमौ पेतुस्ते शोणितोक्षिताः अतिमात्रं शरौघेण पीड्यमानौ नरोत्तमौ तानिषून्पततो भल्लैः अनेकैर्निचकृन्ततुः यतो हि ददृशा ते तौ शरान्निपततः सितान् ततस्तु तौ दाशरथी ससृजातेऽस्त्रमुत्तमम् रावणिस्तु दिशः सर्वाः रथेनातिरथः पतन् विव्याध तौ दाशरथी लघ्वस्त्रो निशितैः शरैः तेनातिविद्धौ तौ वीरौ रुक्मपुङ्खैः सुसंहितैः बभूवतुर्दाशरथी पुष्पिताविव किंशुकौ नास्य वेदगतिं कश्चित् न च रूपं धनुः शरान् न चान्यद्विदितं किञ्चित् सूर्यस्येवाभ्रसंप्लवे तेन विद्धाश्च हरयः निहताश्च गतासवः बभूवुः शतशस्तत्र पतिता धरणीतले
लक्ष्मणस्तु सुसंक्रुद्धः भ्रातरं वाक्यमब्रवीत् ब्राह्ममस्त्रं प्रयोक्ष्यामि वधार्थं सर्वरक्षसाम् तमुवाच ततो रामः लक्ष्मणं शुभलक्षणं नैकस्य हेतो रक्षांसि पृथिव्यां हन्तुमर्हसि अयुध्यमानं प्रच्छन्नं प्राञ्जलिं शरणागतं पलायन्तं प्रमत्तं वा न त्वं हन्तुमिहार्हसि अस्यैव तु वधे यत्नं करिष्यावो महाबला आदेक्ष्यावो महावेगान् अस्त्रान् आसीविषोपमान् तमेनं मायिनं क्षुद्रम् अन्तर्हितरथं बलात् राक्षसं निहनिष्यन्ति दृष्ट्वा वानरयूथपाः यद्येष भूमिं विशते दिवं वा रसातलं वापि नभस्थलं वा एवं निगूढोऽपि ममास्त्रदग्धः पतिष्यते भूमितले गताशुः इत्येवमुक्त्वा वचनं महात्मा रघुप्रवीरः प्लवगर्षभैर्वृतः वधाय रौद्रस्य नृशंसकर्मणः तदा महात्मा त्वरितं निरीक्षते इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 80तमः सर्गः।